देव सवितत्वरितानि परासुव भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्य ननघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च नमः परमात्मने नमः पाणिनिकाध्यायन पतञ्जलिभ्यः सर्वेभ्यः नमस्काराः। नमस्ते महोदय। नमो नमः। तत्र वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। वर्गस्यास्य 42 पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। इन्द्रस्य 35 नामसु कानिचन नामानि वास्तोष्पतिः सुरपतिर्बलारातिः शचीपतिः जम्भभेदी हरिहयः स्वाराण्णमुचिसूदनः इति पद्येन पठितानि। अवशिष्टानि अन्यानि कानिचन नामानि अद्य वयमग्रे पठिष्यामः। एवञ्च अस्माकं क्रमे 43 पाठस्य आरम्भः जायते। सङ्क्रन्दनो दुश्च्यवनः तुषाराण्मेघवाहनः आखण्डलः सहस्राक्षः रिभुक्षाः तस्य तु प्रिया इत्यस्य अन्वयः अग्रिमेण पद्येन भवति। तस्य तु प्रिया इति। एतावता श्लोकेन तत्र अन्यानि नामानि उक्तानि भवन्ति। सङ्क्रन्दनः इति तत्र नाम वर्तते। एतद्विषये कथयति सङ्क्रन्दयति। क्षणमेकम्। सङ्क्रन्दयति क्रदि आह्वाने रोदने च सम्यक्तया रोदनं कारयति। दुष्टानां दैत्यानां वा तर्हि किं कथयति? ल्युः अर्थात् नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इति अनेन सूत्रेण तत्र णिजन्तात् सङ्क्रन्दि इति धातोः ल्यु प्रत्ययः। ल्यु इत्यत्र यु अवशिष्यते, तस्य अनादेशः सङ्क्रन्दि अनिडादौ आर्धधातुके परतः णेर्लोपः णेरಣಿति। अतः सङ्क्रन्द अन सङ्क्रन्दन सम उपसर्गः भवति इति वयं जानीमः एव। सङ्क्रन्दनः नाम यः रोदनं कारयति अथवा क्रन्दनं कारयति दुष्टानाम् अथवा कदाचित् दैत्यानामपि। अग्रिमः शब्दः तत्र भवति दुश्च्यवनः इति। तत्र दुःखेन अथवा दुष्टम् अथवा दुष्टेषु वा च्यवनं नाम गतिः। च्यु धातुः गत्यर्थकः। ल्युडन्तं च्यवनं। च्यु धातुः ल्युट् कृतः। ल्युटः यु तस्य अनादेशः। धातोः गुणः अवादेशश्च। च्यो अन च्यव अन च्यवन। तर्हि
दुःखेन च्यवनम् अस्य कदाचित्। हम्म, यदा दैत्याः पीडयन्ति। अथ दुष्टं च्यवनम् अस्य, एवम् एवं रीत्या चेत् तर्हि तु द्रष्टव्यं सङ्गतिः। परन्तु अत्र तु सङ्गतिः भवति दुष्टेषु च्यवनं, नाम दुष्टाः ये भवन्ति तेषु गत्वा गतिं करोति। हम्म, हम्म। दुस्सहः च्यवनः मुनिः अस्य, एवमपि व्युत्पादयन्ति। च्यवनः कश्चन मुनिरपि अस्ति खलु। च्यवनप्राशः इत्यादिषु प्रसिद्धतया श्रूयते। दुस्सहः च्यवनः नाम दुःखेन अथवा क्लेशेन दुश्शकतया सह्यते यः सः च्यवनः। तत्रापि ऐतिह्यं द्रष्टव्यं यदि एवं रीत्या व्युत्पत्तिः क्रियमाणा अस्ति। तर्हि दुस् इति पूर्वपदे अथवा उपपदे सति हम्म, नाम दुःखेन इत्यर्थे वा दुष्टेषु इत्यर्थे वा दुर् अथवा दुस् एतस्य प्रयोगः स्वीक्रियते। सन्धिकार्यं कृत्वा दुश्च्यवन इति रूपं सिद्धं भवति। सम्यक्। अग्रे अस्ति तुराशाट् इति। तत्र किं कथयति पश्यन्तु। तुतोर्ति इति तुरः। तर्हि तुतोर्ति नाम तुर त्वरणे, यः त्वरां करोति, शैघ्र्यम् आचरति, सः तुरः भवति। तर्हि एषः जौहोत्यादिकः धातुः कः तुर् इति। हम्म? युगपधज्ञाप्रीकिरः कः अनेन सूत्रेण कप्रत्ययः भवति। तुर् क एतस्य ककारः इति तुरा विभक्तिकार्ये कृते तुरः इति सिद्ध्यति। तुर इति शब्दः यदा साधितः तदा अग्रे इतोपि विग्रहः अत्र भवति। तुरम् अर्थात् वेगवन्तं। त्वरणे इत्युक्तं खलु, त्वरा नाम वेगः। तुरम् अर्थात् वेगवन्तं साहयति, अभिभवति। हम्म? वेगवतः अभिभवं करोति खलु। अभिभवः तत्र पराभवः अथवा पराजयः अथवा तिरस्कारः इति अर्थः भवन्ति। अधेः प्रसहने इति सूत्रे प्रसहनम् अभिभवः इति वृत्तेः नाम साहयति एतस्य अभिभवति इत्यपि अर्थः भवति इत्यत्र प्रमाणं दर्शयति। इति वृत्तेः नाम एवं वृत्तिः दृश्यते। काशिका वृत्तिः वा अथवा भाष्येऽपि कदाचित् स्यात्। तर्हि साहयति इति निजन्तम् अस्ति सः मर्षणे प्रकृते अभिभवार्थे। तर्हि तुर इति कर्मण्युपपदे सः धातुः यः निजन्तः, तस्मात् निजन्तात् सः धातोः क्विप् इति प्रत्ययः भवति कर्त्रर्थे। ततः क्विपः तु सर्वलोपः भवति। आम्, णिचः अपि लोपः भवति। णेरणिटि अनिडादु आर्धधातुके परे एषः क्विप् आर्धधातुकसंज्ञां भजते एव खलु। का स्थितिः आयाता सुब्लुक् इत्यादिकं कृत्वा तुर सः, तुर सः हाँ हाँ न णिजाश्रिता उपधा वृद्धिस्तु स्थास्यति साः। अत उपधायाः इत्यनेन तुर साः इति। ततः सहे साडसः इत्यनेन स एतस्य षत्वं भवति तुर शाः। सम्यक्। तदनन्तरं
अत्र पूर्वपदमस्ति खलु तुर इति तस्य म्, आ, दीर्घार्थम् अपि कथयति सूत्रमस्ति अन्येषामपि दृश्यते। म्, तर्हि तेन रेफोत्तरवर्तिनः अकारस्य किं भवति आकारः भवति तुरा साह् इति हकारान्तशब्दः खलु। तदनन्तरं दीर्घोऽपि कृतः। तदनन्तरं किमस्ति तत् होढः इत्यनेन हकारस्य ढकारः तुरा साढ तस्य झलां जष्वन्त इत्यनेन डकारः तुरा साड् वावसाने इत्यनेन चर्त्वेन तुरा सा क्षन्तः षत्वमपि कृतं खलु वावसाने इत्यनेन विकल्पेन चर्त्वेन प्रथमा एकवचने रूपद्वयं भवति तुरा षाट् तुरा षाड् इति तुरा षाट् तुरा षाड् तुरा साहौ तुरा साहः तुरा साहं तुरा साहौ तुरा साहः इत्यादीनि रूपाणि अत्र भवन्ति। तर्हि वेगवन्तं कमपि दैत्यादिकं तत्र दैत्यादिकस्य वेगवतः दैत्यादिकस्य पराजयम् अभिभवं यः करोति सः तुराशाट् इन्द्रः इति भावः। अत्र दीर्घाद्दिनिमित्तम् अन्य उपायाः केचन सन्ति पठितुं शक्यन्ते रिक्ते काले अस्तु। महोदय, आम् तुरः तुरम् इति वदति किल, तत्र तुरधातु तत् चतुरः इति तस्मात् एव निष्पन्नः वा? न तत्र तु चतेरुरन् इति उणादिसूत्रं भवति। एवं वा? तत्र अस्तु। चतेरुरन् चतुरः तेन किं भवति उरन् इति प्रत्ययः भवति इति स्मरामि। चतधातुः भवति तत्र ओ, चत्यते याच्यते याचनार्थे एवं वा? अस्तु अस्तु। अथवा धातूनाम् अनेकार्थत्वं भवति। अतः चतुरः नाम कार्यक्षमः निरालस्यः दक्षः पेसलः पटुः उष्णः इत्यादय निपुणः इत्यादयः पर्यायशब्दाः कल्पद्रुमे अपि दृश्यन्ते। अपि च साहयति इति प्रोत्साहयति तदर्थं वा? हम्म, हा न अभिभवार्थः अस्ति अत्र। पराजयं करोति इति। आमामां पराजयं नणिच् यदि तु अत्र प्रेरणार्थकः णिच् तर्हि तु पराजयं कारयति इति अर्थः आगमिष्यति। सः धातुः तु स्वार्थण्यन्तः न भवति खलु पश्यामः एकवारं सः शः मर्षणे इति अस्ति धातु सः अच्छा ये तो सूत्रपाठ निकला है शः प्रायः स्वार्थण्यन्तः नास्ति इति स्मरामि कदाचित् स्यादपि अस्ति खलु शः मर्षणे सत्यं स्वार्थण्यन्तः तर्हि उभयतार्थः आगमिष्यति अत्र यदि वयं स्वार्थण्यन्तं स्वीकुर्मः तर्हि तु पराजयं करोति इति अर्थः भविष्यति। यदि वयं हेतुमण्यन्तं स्वीकुर्मः अर्थात् प्रेरणार्थकं णिजन्तं स्वीकुर्मः तदा तु पराजयं कारयति इति अर्थः भविष्यति महोदय। अस्तु। अस्तु ततः अग्रे पश्यामः मध्ये विवरणम् अस्ति अन्येषां मतं खण्डनादिकं सर्वम् अग्रे एकक्षणं कुत्र गतम् अत्र अस्ति मेघवाहनः इति अस्ति तर्हि तदर्थं तत्र तु सरलमेव अस्ति मेघाः वाहनम् अस्य सः मेघानामेव वाहनं कृत्वा आगच्छति इति उच्यते। ञः धातोः अच् प्रत्ययं कृत्वा न्यङ्क्वादिनां चित्तेन कुत्वादिकं कृत्वा मेघशब्दः अग्रे पठ्येत कदाचित् आगमिष्यति तत् वाहयति आम् तत्र मेघनादः इति इन्द्रस्य पुत्रः अस्ति किल, तत्र एषः तु रावणस्य खलु सः
हा क्षम्यतां रावणस्य पुत्रः अस्ति क्षम्यतां क्षम्यतां तत्र तु मेघवाहनः अस्तु एतस्यापि एवं भवति वा अस्तु न न अत्र पुत्रः नास्ति, वाहनम् अस्ति। वाहयति, प्रापयति, नयति वा इति वाहनम्, एवं खलु। अस्तु महोदय अतः एतस्य वाहनानि अथवा वाहनं मेघः भवन्ति, मेघः नामेव वाहनं निर्माति एषः। अत एव तत्र नाम लाक्षणिकः अर्थः भवति यथा अग्रे गत्वा कारयन्ति सैन्टिस्ट् मेघवाहन हा न न तत्तु भवेत् अत्र नाम वर्षणस्य देवः इन्द्रः इत्युच्यते खलु। सत्यं तस्मिन् अर्थे प्रायः हा समीचीनं अतः एव रीत्या मेघा च वर्षणं कुर्वन्ति। हा, तर्हि मेघाः वाहनमस्य इति बहुव्रीहिः। वः प्रापणेति धातोः णिजन्तात् धातोः ल्युडन्तः शब्दः वाहनं वाहन इति सिद्ध्यति। मेघान् वाहयति इति कर्मण्युपपदे अपि वः णियन्तात् धातोः ल्युप्रत्यय नन्दिगृहपदादिभ्यो ल्युणिन्य चैतन्य ल्युप्रत्ययसत्यपि मेघवाहनः इति सिद्ध्यति। आखण्डलः अग्रिमः शब्दः खडिभेदने आखण्डयति। अत्र उणादिसूत्रं भवति एकं वृषादिभ्यः कलच् इति। कारयाने भवति खलु क्लच्, एतत् किञ्चित् भिन्नम् अस्ति, एतत् कलच् अस्ति। अस्तु अस्ति, एतत् किञ्चित् भिन्नम् अस्ति। अहं छात्रान् तथा छात्राः सूत्रं न स्मरन्ति खलु महाविद्यालये, तदा तान् एवं युक्तिः वदामि स्मारणाय। क्लच जानते हो ना, बाइक का क्लच, बस क में अ जोड़ देना है, कलच। अस्तु, तर्हि आङ् उपसर्गपूर्वकात् खडि, खडि इदित् अस्ति, अतः इदित्वान्नुं भवति, णिच् भवति, कलच् भवति। अतः णिच् कलच् सर्वं भवति। ततः आखण्ड इ आल, कलचः अल अवशिष्यते। ककारस्य लशक्वतद्धितित्यनेन चकारस्य हलन्त्यमित्यनेन इति संज्ञया णेर्लोपः भवति। आखण्ड अलः, आखण्डलः विभक्तिकार्यं कृतं, तर्हि अ, आखण्डलः इति रूपं सिद्धं भवति। कर्तृर्थे करच् प्रत्ययः नाम तदेव। आ अर्थात् समन्तात् भेदनं करोति। भेदनं भिदिर्विदारणे नाम विदारणं करोति। यथा क्वचित् वृष्टिः भवेत्, तत्र पर्वतः एव पतति, अधः आगत्य सर्वं नश्यति, अथवा क्वचित् मेघं युगपदेव पातयित्वा सर्वं कदाचित् दैत्यानामपि भेदनं करोति एव वक्तुं शक्यते। अग्रिमः शब्दः कः? सहस्रा न, न, सह सहस्राक्ष अस्ति सहस्राक्ष वा? आम्, सहस्राक्षः। ओ, एतत्तु विष्णोः अपि नामान्तरं भवति वेदे। आम् आम् ईश्वर सहस्राक्ष विभुक्षा। अस्तु, आम्, तर्हि सहस्रम् अक्षीण्यस्य, एकसहस्रं नेत्राणि सन्ति तस्य। तत्र वस्तुतः वेदे इन्द्रशब्दः ईश्वराय एव प्रयुक्तः अस्ति। यावन्तः पर्यायशब्दाः अस्माभिः पठिताः अत्र 35, एते सर्वेपि शब्दाः सर्वव्यापकस्य ईश्वरस्य अर्थे अपि भवन्ति। पौराणिकः इन्द्रः एकः यः अस्ति पुराणकल्पनानुसारं, तथापि भवत्येव। तर्हि सहस्रम् अक्षिणां सहस्रं नेत्राणि नाम तस्य व्यापकत्वम् अस्ति। सः सर्वत्र विद्यमानः अस्ति, सर्वान् पश्यति, कोऽपि तस्य दृशः अथवा दृष्टेः पारोक्ष्यं न भजते।
तर्हि सहस्रम् अक्षिणी अस्य इति बहुव्रीहिः भवति। सहस्र अक्षि, अक्षि इति इकारान्तशब्दः। अक्षन्तात् बहुव्रीहौ सख्यक्षणो ह्स्वाङ्गात् शच् इति सूत्रमस्ति। एतेन सूत्रेण शच् प्रत्ययः भवति। शचः चकारस्य इति संज्ञा हलन्त्यमित्यनेन, षकारस्य शः प्रत्ययस्य इत्यनेन अ अवशिष्यते। सहस्र अक्षि, सवर्णदीर्घं कुर्मः, सहस्राक्षि अ यस्य चैतन्येन क्षि इत्यत्र विद्यमानस्य इकारस्य लोपः। सहस्राक्ष सहस्राक्ष विभक्तिकार्ये कृते सहस्राक्षः इति रूपं सिद्धं भवति। सम्यक्। महोदय क्षम्यतां महोदय, अत्र सूत्रसङ्ख्या महोदय दोषाय प्रतीयते महोदय। स्यात् स्यात् स्यात्, तर्हि करेक्ट् कुर्मः। 54113 इति मन्ये महोदय, हा शच् हा प्रत्ययस्य। हा, तर्हि तत् समीकुर्मः। अन्तिमं नाम अस्ति ऋभुक्षा। तत्र व्युत्पादयति। किं कथयति? ऋभवः। ऋभवः नाम देवताः। ऋभुशब्दः देवतार्थे भवति। क्षियन्ति अत्र, क्षी धातुः निवासार्थे गत्यर्थे च। तर्हि ऋभवाः वासं कुर्वन्ति अथवा गतिं प्राप्नुवन्ति अत्र अस्मिन्। कस्मिन्? यत्र इन्द्रः भवति। अधिकरणेन अत्र इन्द्रः एव ग्राह्यः। अत्र, अत्र इति सप्तम्यर्थे त्रल् अस्ति खलु, सप्तम्यास्त्रल् इति सप्तम्यन्तात्रल् अस्ति खलु। नाम यस्मिन् सति ऋभवः गतिमन्तो भवन्ति इति भावः। तर्हि ऋभु इति उपपदे आ, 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 ऋभु क्षि, हा वदति खलु, ड वार्तिकमस्ति। 321101 पश्यामः गत्वा किमस्ति। अन्येभ्यो अपि दृश्यते इति अस्ति वा? 3211 संख्यया अपि सूत्रं झटिति आगच्छति वा अन्वेषणसमये? 101 3211 एतदस्ति। हा, सप्तम्यां जनेरडः, सत्यम्। अत्र न न न, अन्येष्वपि दृश्यते। सम्यक् सम्यक्। ते अत्र वार्तिकम् अस्ति वा? पञ्चम्यां जातकर्मणि वार्तिकं तु न दृश्यते। तर्हि अत्रापि लेखनदोषः वा? एतेन वा इति लिखितम्। अस्तु, सूत्रेण एव साक्षात् डप् प्रत्ययः भवितुमर्हति खलु, अन्येष्वपि दृश्यते इति। अतः रि ऋभु क्षि ड, ड एतस्य डकारस्य इति संज्ञा अ अवशिष्यते। डित्तसामर्थ्यात् अभस्यापि टेर्लोपः भवति टेः इति सूत्रेण। ऋभु क्षि इत्यत्र टिः कः? इ, तस्य लोपः। ऋभु क्ष ऋभुक्षा विभक्तिकार्ये कृते ऋभुक्षः इति शब्दः सिद्धः भवति। हा न न, तर्हि तु मया पूर्वं सम्यक् न उक्तं। नाम अधिकरणे, अधिकरणे अर्थे इति न, परन्तु न, अधिकरणेन अत्र इन्द्रः न ग्राह्यः, स्वर्गः ग्राह्यः। ऋभवः यत्र, ऋभवः अर्थात् देवताः अथवा देवाः यत्र क्षीयन्ति नाम वसन्ति, सः कः? स्वर्गः। ऋभुक्षशब्दः, ऋभुक्षशब्दस्य कः अर्थः? स्वर्गः। तदेव कथयति ऋभुक्षः स्वर्गवज्रयोः इति विश्वकोशे अस्ति। सः अस्य अस्ति इति अर्थे ऋभुक्षशब्दात् अत इनि ठनौ अनेन सूत्रेण इनि प्रत्ययः भवति, तस्य इन् अवशिष्यते। ऋभुक्षा इन्।
आम् ततः यस्य इत्यनेन अलोपः ऋभुक्षिन् ततः आ, अत्र प्रथमा विभक्तेः नाम ऋभुक्षिन् इति शब्दः सिद्धश्चेदपि ऋभुक्षी ऋभुक्षिणौ ऋभुक्षिणः एव रूपाणि न भवन्ति। पथिन् शब्दस्य यथा रूपाणि भवन्ति पन्थाः पन्थानौ पन्थानः पथिवत् इति उक्तं खलु। पथिमथि पथिमत्रिभुक्षामात् इत्यादि व्यवस्था अस्ति खलु तत्र शब्दाधिकारे अतः ऋभुक्षाः इति प्रथमाविभक्तेः एकवचने अत्र रूपं भवति इति तत्र अवगन्तव्यं मान्यः। तदर्थं यदि शब्दाधिकारस्य प्रक्रिया भवद्भिः पठिता स्यात् तर्हि ज्ञायेत अन्यथा तत्र तदेव अत्र ऋभुक्षिन्स् प्रत्ययः भवति पथिमत्रिभुक्षामात् इत्यनेन नकारस्य आत्वं भवति इतोत् सर्वनामस्थाने इत्यनेन अकारादेशः एतत् सर्वं कृत्वा विभक्तिकार्यं कृत्वा ऋभुक्षाः इति रूपं सिद्धं भवति। तत्र ऋभुक्षा ऋभुक्षाणौ ऋभुक्षाणः ऋभुक्षाणं ऋभुक्षाणौ ऋभुक्षः इत्यादीनि रूपाणि भवन्ति। एतानि 35 इन्द्रस्य नामानि भवन्ति। अग्रे तस्य पत्न्याः विषये वक्ष्यते। तस्य तु प्रिया नाम तस्य या प्रिया अर्थात् पत्नी या अस्ति पुलोमजा शचीन्द्राणि इत्यादिकं तु वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे भवताम् अन्ये केऽपि प्रश्नाः सन्ति तान् पृच्छामः अन्यथा समूहे ये प्रश्नाः भवद्भिः पृष्टाः सन्ति तेषां विषयेऽपि चर्चां कुर्मः। महोदय। महोदय अत्र यः पङ्क्तिद्वयमस्ति महोदय अन्ते हम्म, यद् वा ऋच्छति ईर्यति वा हाँ महोदय अस्य को अर्थः पुनश्च अग्रे अपि महोदय अन्तेर्भुक्षिणक प्रत्यये नाम एवमपि भवितुमर्हति। रि धातुः अर्तेर्भुक्षि अ, नक् प्रत्ययः यद्वा ऋच्छति ईर्यति वा ऋभुक्ष ऋभुक्ष ऋ धातुः यद्वा ऋच्छति ईर्यति वा तर्हि एतेन ऋ रि रि ऋ इति शब्दः भिन्नः साधितः। पुनः हा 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 न न न न पश्यतु अवगतं वा मया अधुना अवगतं वदामि अर्तेः अर्थात् ऋ धातुः रि वाली ऋषि वाली री जो बोलते हैं ना ऋ धातोः भुक्षिनक् इति प्रत्ययः एव ते इति गुणः अस्ति तस्य किल तत्तु गुणः तत्तु गुणः परन्तु अस्ति। एषः वदति न भुक्षिनक् इति प्रत्ययः एव भवतु इति। तर्हि भुक्षिनक् इति प्रत्ययस्य किम् अवशिष्यते भुक्षिन् अवशिष्यते ककारस्य इति संज्ञा नकारोत्तरवर्ती अकारः उच्चारणार्थः कित्वात् धातोः गुणः न भवति अतः ऋ तथैव तिष्ठति ऋभुक्षिन् इति। ऋच्छति ऋच्छ धातुः प्रायः पश्यच्छधौषीयसीदाः स्वातन्त्र्येण ऋच्छ धातुः अस्ति वा अथवा आदेशत्वेन आगच्छति खलु एषः धातुः पाघ्रात्मस्थाम्ना दानदृश्यर्ति सदसदाम् इत्यादिकमस्ति खलु ऋ धातोः स्थाने ऋच्छ इति आदेशः भवति इति चिन्तयामि। हाँ स्वातन्त्र्येणापि अस्ति तौदादिकः ऋच्छ गतीन्द्रियप्रलयमूर्तिभावेषु। तौ इति अर्थे अस्ति अस्ति नास्ति गति हाँ इति अर्थे ऋच्छति इति गति इति अर्थे अपि अस्ति न महोदय। गतिप्रापणार्थे अपि भवति। हाँ गतिप्रापणार्थे अस्य अपि। स्थाने ऋच्छ इति आदेशः पाघ्रात्मस्थामनादानदृश्यर्ति इत्यादि सूत्रेण अपि भवति। पुनः हम्म, स्वातन्त्र्येणापि ऋच्छ धातुः अस्ति अस्तु। ऋच् धातु अस्ति। गत्यर्थः ईर्यति नाम गच्छति तत्र ईर्यति एतस्यापि गच्छति इत्यर्थः भवति। अतः तत्र प्रकारान्तरेण ऋ धातोः ऋभुक्षिणक् इति प्रत्ययः एव कल्प्यते तथापि सेत्स्यति इति भावः। सम्यक्। अस्तु महोदय एकवारं महोदय दुश्च्यवन् इति हम्म, शब्दं प्रति सरतु महोदय तत्र महोदय हम्म।
आम् अत्र अत्र महोदय दुःखेन दुष्टं दुष्टेषु वा च्यवनम् अस्य अत्र बहुव्रीहि समासः अस्ति महोदय। आम् आम्। अस्तु पुनः महोदय अत्र दु सह च्यवनो मुनि अस्य अस्ति महोदय अस्य को अर्थः महोदय। अत्र उत्तरपद लोपः अपि ज्ञातव्यः। दुस्सहः च्यवनः यस्य, मुनिः तु तत्र च्यवनः मुनिः अस्ति इति कथनाय उक्तं, समासे मुनिः नान्तर्भवति। दुस्सह च्यवनः अस्य, मतलब कि च्यवन नाम का जो मुनि है उसे यह सहन नहीं कर सकता, तदर्थम तत्र इतिहासः द्रष्टव्यः पुराणे। कुछ च्यवन के साथ 36 का आंकड़ा था क्या, अथवा च्यवन च्यवन ऋषि ने कहीं इसको अच्छे से सीख लगाई थी क्या, तंग वंग कहीं किया था क्या, तथा द्रष्टव्य। अहं तं प्रसंगं न जानामि, परन्तु अत्र प्रसंगं दृष्ट्वा ज्ञायते। नाम तम् एषः सोढुं न शक्नोति, कं च्यवनम्। कदाचित् ताडितवान् स्यात् एकम्, अथवा किमपि स्यात् पुराणप्रसङ्गः द्रष्टव्यः कथं दुस्सहः, मतलब कि क्लेश से सहन करता है ये च्यवन मुनि को, अतः एषः दुश्च्यवनः अपि अस्ति, एवमपि व्युत्पत्तिः उच्यते। सः एतस्य लोपः भवति अत्र। महोदय तस्मिन् विषये एव च्यवनप्राश इत्यस्य अर्थः अपि उक्तः भवता, किमस्ति तत्? च्यवनः आयुर्वेद पंडितः अपि इति श्रूयते, अतः सः एकं तादृशम् औषधं निर्मितवान् यद् भुक्त्वा जनाः वृद्धा एव न भवन्ति, कदाचित् मरणमपि न प्राप्नुवन्ति। सः हिमालयस्य, नाम सः प्राश्यते इति प्राशः, अश्यते इति आशः, प्रकृष्टतया अश्यते इति प्राशः, अशभोजने अश्नाति अश्नीतः अश्नन्ति इत्यादि रूपाणि भवन्ति। आम् आम् अश्न। हा हा हा। तर्हि च्यवनेन निर्मितः प्राशः नाम प्रकृष्टः आशः, आशः नाम आहारः, अथवा भावे नहीं चेत् खादनक्रिया, अथवा कर्मणि चेत् तर्हि आहारः इत्यपि भवितुम् अर्हति। अतएव वदामः खलु प्रातराशः जातः वा, अर्थात् प्रातःकालभोजनम् अथवा उपाहारः जातः वा, उपाहारः नाम प्रातराशः इति, अतः तत्र वदामः। अतः च्यवन च्यवनेन निर्मितः प्राशः, च्यवननिर्मितः प्राशः च्यवनप्राशः, तत् स हिमालयस्य अत्यन्तं दुर्लभ औषधसमूहं सङ्कलय्य विविधानां रोगाणां निवारकं, चिरकालं यावत् वृद्धावस्थातः दूरे स्थापयितुं, कदाचित् नाम यथा हनुमान् महोदयः लक्ष्मणमहोदयाय तस्य यदा मेघनादस्य शक्तिः लग्ना हृदये, मूर्छा प्राप्ता यदा तेन, तदा हिमालयमागत्य इतः सञ्जीवन्य औषधं नीतवान्। तथा सञ्जीवनी औषधानां सङ्कलनं कृत्वा एषः अपि एकं विशिष्टं प्राशं निर्मितवान्। अद्यत्वेपि एतत् लभ्यते, यथा डाबर् च्यवनप्राशः, पतञ्जलिच्यवनप्राशः, परन्तु अधुना तु सः कालः कुत्र, नाम तथा प्योर रूपेण, प्योरिटी, अथवा यथा च्यवनः स्वयं निर्मितवान् तथा विरलतया एव अधुनापि लभ्यते, एवं तथा उच्यते च्यवनप्राशः। उत्तमम् उत्तमं महोदय, अधुना एव ज्ञातम्। मम पुत्रः स्मर्यते, सः चम्प्राच् चम्प्राच् ददातु, चम्प्राचं ददातु। तत्र पतञ्जलिजनाः बालच्यवनप्राशमपि निर्मितवन्तः सन्ति एकं, तद् बालानां कृते उपयोगाय भवति। अतः रात्रौ शयनं तदा यदा तद् दीयते, अन्यथा न करोति सः शयनम्। अस्तु अस्तु। हा भवतः। रुचिकरम् अस्ति तत्तु। हा रुचिः भवति तत्र। अत्र विशिष्य अस्माभिः पर्वतेषु अद्यत्वे यथा हिमपातः आरब्धः अस्ति अत्र पार्श्वस्थपर्वतेषु, नाम यत्र अहमस्मि ततः 10-15 किलोमीटर् दूरे इदानीं हिमम् अस्ति पर्वतेषु। तर्हि अत्र शीतकाले जीवनीयं यदि, तर्हि एतादृशं
आलम्बनीयं भवति आयुर्वेदादिकं च्यवनप्राशः किञ्चित् किञ्चित्। यद्यपि अहं तु न खादामि, यतः सद्यः युवा अस्मि। युवत्वम् अनुभूयते। अ, वृद्धाः तु तद्विना अत्र न शक्नुवन्ति, अन्यथा मरणं प्राप्नुयुः शीतकाले। अपि च अत्रत्यः आहारः अपि तथा भवति, यथा चणकाः, राजमाषः, पर्वतीयः राजमाषः एकः भवति। एकः राजमाषः सामान्यतया यः हरियाणा पञ्जाब् इत्यादिषु उत्पद्यते तत्र भुज्यते तन्न। एकमत्रत्यं भवति पर्वतीयं, तद् हिमक्षेत्रे एव उत्पद्यते। तद् वयं खादामः चेत् शरीरे औष्ण्यम् उत्पद्यते, तथा हीट् भवति तत्। अतः प्रकृत्या तथा तथा पदार्थाः तत्र तत्र वसते जनाय प्रदत्ताः सन्ति, येन जीवनमग्रे चलति मन्यः। अस्तु। हाँ, भवतः केचन प्रश्नाः? महोदय महोदय एक निमिषं महोदय, एक अन्य अपि सन्देहः अस्ति महोदय। अत्र तुराशः इति शब्दे महोदय अत्र अमित शाह स्मर्यते वा? अस्तु अस्तु। हाँ, हाँ, वदतु। हाँ, महोदय अत्र अत्र विशेषेण महोदय वादिगणीय सह धातु स्वीकृत्य महोदय रूपं सिद्धं महोदय, तत्र महोदय किं महोदय अत्र ण्यन्त महोदय कुत्रचित् महोदय अन्तर्भावित ण्यन्तं स्वीकृत्य अपि अर्थ लभते महोदय, अत्र तादृशं भवतः तु नास्ति भवतः एकस्मिन् वाक्ये 10 वारं तु महोदय इत्येव आगच्छति, मह्यं रोचते। अन्यथा न मम चिन्तयतु अहं। मम स्वभावः तादृशः महोदय। न, अहं सामान्यतया हासाय वदामि। भवतः न न एवं वार्तालापः मह्यं रोचते, तत्र नाम हासव्यङ्ग्यं करोमि, कोऽपि मम क्लेशः नास्ति। हा, न न वदतु, पुनः वदतु महोदय। अत्र अस्मिन् वाक्ये हा, गणीय यः धातुः सः अस्ति न महोदय, हा, तं स्वीकृत्य हा, ण्यन्तात् उक्तं महोदय। णिजन्तः। हा, वदतु तर्हि आ, प्रश्नः कः? तर्हि तर्हि महोदय प्रश्नः अस्ति अत्र अन्तर्भावित निजन्त अस्ति इति हम्म, क्वचित् उपयोक्तव्य अपि महोदय अत्र लभते, हम्म। न, यतोहि अन्तर्भावितण्यर्थः किं भवति नाम, तत्र णिच् न भवति, तस्य अर्थः भवति। अस्ति। अ, अत्र तु णिच् अपेक्षितः अपि, पश्चात् तस्य लोपः भवति, परन्तु सः अपेक्षितः किमर्थं? यतः सः धातोः उपधावृद्धिः करणीया केन? अतो उपधायाः। अतएव साः इति जातम्, अन्यथा धातुः तु सः इति अस्ति। स च भविष्यति अत उपधायाः इति सूत्रेण, सा च वृद्धिः। अत उपधायाः इति सूत्रस्य कृते च णित् प्रत्ययः परतः अपेक्षितः, स च णिच् एव अस्ति। अतः अन्तर्भावितण्यर्थव्यवस्था अत्र आश्रयितुं न शक्यते महोदय। अन्यथा तुरा शाट् इति न भविष्यति, तुरा षट् इति भविष्यति, अनिष्टं भविष्यति। सम्यक्। अवगतं महोदय, अवगतं, धन्यवादः। समूहे भवान् किम् उक्तवान् पश्यामि। अरे, तत् बहु बहु अस्ति। भवतां तु बहु चर्चा जाता अस्ति अत्र। हम्म, बिडौजा इत्यतः कोऽपि आसीत् वा प्रश्नः? बिडौजा इत्यत्र भवान् किं कथयति? बिडौजाः कौमुद्यां बिड् विभेदने धातुः न दृश्यते। बिट् बिड्, हा, महोदय अस्य विषये तु उक्तवान् आसीत् खलु अधः गते? अधः अधः प्रश्न अधः सन्ति। कुत्र अस्ति? दिवस्पतिः एतदपि उक्तं। तस्मात् अस्ति अक्टोबर्। दशम्याः शुभकामनाः। आराति इत्यतः वा? आम् महोदय, तस्मात् आम्। हा, अस्तु अस्तु। आराति इत्यत्र न, एतद् एषः शब्दः अत्र नागतः खलु, अथवा आगतः? कस्मिन् श्लोके आगतः? गतवर्गे महोदय, हा, गतवर्गे। हा, कः शब्दः? पठामि एकवारम्। आराति इति प्रत्ययद्वयेन सिद्धः, तिङ् तिच् इति प्रकारद्वयं साधु। हा,
आराति न, क्तिन् यदि अस्ति तर्हि तु स्त्रीलिङ्गे स्यात्। कः शब्दः आसीत् तत्र स्मारयतु। बल आराति। बलारातिः। हाँ, एवम्। बल अत्र अस्ति खलु कुत्र सुनासिरः सुत्रामवास्तुष्पति सुरपतिर्बलारातिः शचीपतिः इति। हम्म। तर्हि एतेन किम् उक्तम् अस्य विषये, कथितः श्लोकः एषः 43। अच्छा, गते पाठे एव एतत् जातमस्ति। सम्यक्, तर्हि पश्यामः। तर्हि हा, शच्याः पतिः सङ्क्रन्दन, अत्र अत्र अवधानं कुर्वन्तु, पश्यन्तु कुत्र अस्ति। हा, बलस्य सुरस्य आरातिः। तर्हि एतत् करोतु, कल्पद्रुमे आराति शब्दः पुल्लिङ्गे उक्तः खलु, क्तिन् केन उक्तः, एतेन क्तिन् उक्तः वा? आम महोदय, वाचस्पत्यम। वाचस्पत्यम शब्दकल्प द्रुमे मध्ये भेद अस्ति। तत्तु सत्यम्, एकक्षणं, बलस्य आरातिः। तर्हि आराति शब्दः, हा, भवता तत्र प्रमाणानि अपि दत्तानि सन्ति। अस्तु, आरातिः पुङ् आरातिः क्तिन् शत्रुः पुल्लिङ्गे अपि उक्तवान् अस्ति, तथा न भवति खलु कल्पद्रुमे क्तिच् न। अच्छा, आरातिः अरातिः द्विधा अस्ति, एकक्षणं क्षन्तव्यम्। हा, अराति अपि अस्ति, आराति अपि अस्ति, सम्यक्। तर्हि न राति, क्तिच् तु सम्यक् अस्ति। आराति तत्र आङ् उपसर्गः रा धातु क्तिन् स्वीकृत, क्तिन् स्वीकृत, तर्हि पुल्लिङ्गे कथं, स्त्रियां भवेत् खलु। वाचस्पत्यपि क्तिच् एव अस्ति। हम्म। क्तिन्, तर्हि क्तिन् इति उक्त्वा पुल्लिङ्गं वक्तुं न शक्यते महोदय, तर्हि सः दोषः इत्येव वक्तव्यम्। आम महोदय। अरापि, अतः तत्र क्तिच् एव वक्तव्यः। यतः स्त्रियां क्तिन् इति साक्षात् एव अनुशासनम् अस्ति, अष्टाध्याय्याः। सत्यम। स्वराट् इति व्याख्याने आराजते इति लिखितम्। अत्र आङ् इति किमर्थं प्रयुक्तं पुनः, तत् कुत्र अस्ति, अत्रैव वा अग्रे, आराति अनन्तरमेव आगच्छति वा? अग्रे महोदय, महोदय स्वः, स्वराट् इति। स्वर्गे राजते, स्वः स्वर्गे राजते। भवतः प्रश्नः अस्ति अत्र आङ् इति कस्मिन् अर्थे प्रयुक्तः। अच्छा, सम्यक्। अत्र अत्र महोदय विग्रहवाक्ये स्वेन आ धनेन इति आराजते। आ इति पृथक्तया दत्ता। हा, अतः आ इति, अतः मम मन। हा, आ वदतु महोदय। इति, आ इति न, स्वः स्वर्गे राजते, यदा एवं व्युत्पत्तिः उच्यते खलु, स्वर्गे राजते, तर्हि हा, तदा रोरि इत्यादिकम् आसीत्, दीर्घः भवति, सम्यक्। अस्तु, स्वेन आराजते, आ इति शब्दः समन्तात्, चारों तरफ, सभी ओर से इति अर्थे अपि प्रयुज्यते। अपि च अव्ययकोशं प्रेषितवान् खलु अहम् एकं समूहे, तत्र आङ् एतस्य अन्य विविधाः अर्थाः भवन्ति, तानपि एकवारं पश्यतु। बहवः अर्थाः सन्ति महोदय, तर्हि बहवः। तत् युक्तियुक्तम् अर्थं, यः इन्द्रेण सह युक्तः भवितुमर्हति, यं कमपि अर्थं स्वीकर्तुं आ, शक्नोमि, आ, नास्ति क्लेशः। महो- महोदय, मम प्रश्नः अस्ति, अत्र आ इति हा, पृथक्तया दत्ता महोदय, हा, योजनं कृत्वा न दत्ता, अतः अत्र उपसर्गत्वेन अस्ति महोदय, नो चेत् परं प्रवचनीय अस्ति। कर्मप्रवचनीय केन, कर्मप्रवचनीय संज्ञां केन भविष्यति संज्ञा, अ, आङ् मर्यादा वचने वा? हाँ, आङ् मर्यादा, मर्यादाभिविधौ महोदय। अभिविधौ मर्यादा मर्यादा। विहिता। तत् यतोहि हाँ, महोदय अद्यतन कक्षा आखण्डयति इति एकमेव पदमस्ति। एकमेव पदं दत्तं। हा, किन्तु अत्र आराजते अति पदद्वयं दृश्यते। हा, हिमालयात् हा, तत्रापि सम्यक् एवमेव। सम्यक् सम्यक्, तथा भवितुमर्हति, निश्चयेन निश्चयेन। यदा कर्मप्रवित् हा कर्म उपपदसमासः अस्ति खलु अत्र, सम्यक् भवितुमर्हति। महोदय, तत्र कर्मप्रवचनीयसंज्ञा अपि अस्ति, तर्हि तत्र पृथक् लेखनीयमस्ति किल, यदि कर्मप्रवचनीयसंज्ञा अस्ति। आम् आम् आम्, अत एव पृथक् लिखितवान् हा, एषः। पृथक् लिखितवान्। आम् आम् इति
कर्मप्रवचनीयसंज्ञा प्राप्नोति इति आम् कारणतः आम् तर्हि तत्र मर्यादा अभिविधिः च इति खलु। सत्यं सत्यं। आङ् अर्थद्वयं मर्यादा अभिविधि च। मर्यादा नाम तद्विना, अभिविधि नाम तेन सह। तर्हि संपूर्ण स्वर्गमपि तस्य हा हा समग्र स्वर्गेण सह। मर्यादा नाम तेन विना, अभिविधि नाम तेन सह तर्हि राजति अभिविधि अध्ये अस्ति वा प्रायः? इति अभिविध्यर्थे आङ् अर्थं स्वीकृत्य ततः अत्र किम् एतत् समासव्यवस्था वक्तव्या अथवा कर्मप्रवचनीयसंज्ञा वक्तव्या। परन्तु महोदय। हाँ जी, हाँ, वदतु वदतु। कर्मप्रवचनीयः यः आङ् तद्योगे विभक्तिः का भवति? पंचमी। पञ्चमी। तो तर्हि अत्र तो महोदय क्रियापदं दृश्यते न। चिन्ता आ न तर्हि स्वर्गात् राजते। तर्हि विभक्तेः अपेक्षा नास्ति तावदेव। अतः अतः अत्र पद एकम् एव भवेत् इति मन्ये महोदय। न न चिन्ता नास्ति। कर्मप्रवचनीयसंज्ञकः क्रियापदेन सह न स्थातुं शक्नोति इति नास्ति खलु। इदानीं यथा ग्रामं प्रति गच्छति तत्र अथवा बुभुक्षितं न प्रतिभाति किञ्चित् अथवा ग्रामं प्रति गच्छति इति यदि वदामः तर्हि ग्रामं तत्र कर्मपदमस्ति अतः भवतु। कदाचित् प्रति गच्छति इति वदामः तर्हि कर्मपदं तत्र अध्याहार्यं तावदेव। तर्हि आराजते इत्यत्र आ इति अस्ति चेत् कस्मात् इति चेत् तत्र अध्याहारेण सह अर्थपूर्तिः करणीया इति चिन्तयामः। तथापि कदाचित् पाठभेदम् अपि पश्यामः। कदाचित् एतत् ज्वाइण्ट् अपि स्यात्, युक्तमपि स्यात्। यतः सङ्गतिः तु तथापि भविष्यति। आराजते न समन्तात् सर्वस्मात् अपि भागात् सर्वमपि भागम् अकुपै कृत्वा कवर् कृत्वा राजते युक् नाम अत्र तत्र आङ् इति युक्तः अस्ति राज्यधातुना सह तथापि सङ्गति भविष्यति। कर्मप्रवचनीयत्वेन अपि सङ्गति भवेत् इति चिन्तयामि। अस्तु इत्युक्ते महोदय करं प्रवचनीयस्य प्रयोगस्य कृते तिङन्तं से अपि वक्तुं शक्नुमः। भवितुम् अर्हति इति चिन्तयामि। परन्तु तदेव तत्र इदानीं तद्योगे पञ्चमी विभक्तिः यस्मिन् अस्ति तत्प्रकृते अध्याहारेण आनेयम् इति चिन्तयामि। यथा स्वेषु देवेषु स्वेन धनेन न न वस्तुतः विग्रहेण तु एवं ज्ञायते यतत्र आ इति धातुना सह अटैच् एव भवेत्। सम्यक् एव उक्तवान् भवान्। यथा आङ् इति कर्मप्रवचनीयत्वं यदि स्वीकृतं तर्हि कर्मप्रवचनीयसंज्ञायाः फलं किम्? तद्योगे पञ्चमी विभक्ति भवति इति फलं खलु। पञ्चमी हाँ, अपाङ् हाँ, परिभिः इति हाँ, सूत्रम्। महोदय महोदय क्वचित् यदि अव्ययी भावसमासः अस्ति तत्र महोदय एकमेव पदं श्रूयते। किन्तु प्रायः करं प्रवचनीय इति यदि अस्ति महोदय तत्र पदद्वयं भवेत् आमाम् इति मन्ये। आम् सम्यक् सम्यक्। तर्हि अत्र तदेव एकमेव पदं स्वीकुरु, धातुना सह एव हाँ, योजयित्वा स्वीकुरु। हाँ, यथा यथा महोदय अद्यतनकक्षाया आखण्डी अपि इति। तत्र साकमेव अस्ति। हाँ हाँ तदर्थं धन्यवादः महोदय। अस्तु अस्तु महोदय अस्तु। महोदय, च्यवनप्राश कथा गूगल सर्च कृत्वा प्राप्तवती। आमां वदतु। च्यवनप्राश न च्यवनमुनिः, तस्य राजा शर्यति इति राजा आसीत्। तस्य कृते यागं करोति च्यवनमुनि। आम् ततः सोमरसं प्राप्नोति। आम् सर्वेषां यदा ददाति अश्विनीकुमारौ अपि ददाति। तथा तदा इन्द्रः वदति अश्विनीकुमारौ तु मर्त्यलोके कार्यं करोति, तेषां न दातव्यम् इति। तथापि च्यवनमुनि तयोः रसं ददाति।
हम्म, तथा इन्द्रमुनि वज्र तस्य आयुधमस्ति खलु हम्म, थण्डर्बोल्ट् वज्रं हस्ते नीत्वा तं मारयितुं गच्छति तदा च्यवनमुनि सः तु बहु राजर्षि अस्ति इति वा न जाने परन्तु तस्य बहवः एसेटिक् पवर् इति आसीत् सः इन्द्रमुनेः हस्तं किं करोति स्टाप् करोति स्थगयति हाँ हाँ तथा तथापि तेषां ज्यूस् ददाति इति कृत्वा तयोः वैर्यम् इन्द्रमुनि च्यवनम् इन्द्र अपि च्यवनमुनेः ओ ओ अतः वैरभावः अस्ति। आम् आम् उत्तमं भगिनि। सम्यक् आसीत् कथा अतः एव उक्तवती अत एव सः उक्तवान् यत् च्यवनः किमुक्तवान् तत्र दुस्सहः च्यवनः तं सोढुं न शक्नोति सः। तं सोढुं न शक्नोति हा, तथा सम्यक् उत्तमं धन्यवादः। तर्हि सम्यक् अग्रे अग्रिमवासरे पठिष्यामः। अद्य मन्ये भवतां प्रश्नः सम्पन्नः अथवा अन्ये सन्ति तर्हि वदन्तु अन्यथा मङ्गलाचरणं कुरु। इन्द्रस्य नामानि समाप्तानि किल महोदय? इन्द्रस्य 35 नामानि नामानि सम्पन्नानि। अस्तु अस्तु। तथा मन्ये। अस्तु तर्हि यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वर्गवर्गस्य प्रथमकाण्डस्य स्वर्गवर्गस्य एषः अस्माकं क्रमे 43 पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः शुभदिनं मान्यः।